कृपया किञ्चित् अधिकं स्यात् चेत् विषयः तादृशः एव अस्ति। सर्वेषामपि विषयः तादृशः एव, परन्तु किं भवति न न्यूनः एव अस्ति। मध्ये मध्ये बहु चर्चाः ग्रन्थे जायन्ते। महान् अस्ति, स्वीकृतस्तु न्यूनः एव। चिन्ता नास्ति, चिन्ता नास्ति। 20निमेषकालं स्वीकृत्य लिङ्गविशेषेण नियन्त्रितं पक्षः दत्तः विषयः अस्ति। लिङ्गविशेषेणापि नियन्त्रितं पक्षत्वम् इति पङ्क्तिव्याख्यानं। तत्र पक्षतायां शिशाधैषाविरविष्टसिद्धिभावः पक्षता इति साधकमानभावः पक्षता इत्युक्तं। तस्य अर्थः शिशाधैषाविरविष्टसिद्धिभावः पक्षता इति। अत्र शिशादेशपदार्थविचारावसरे सत्साध्यविशिष्टतत्पक्षविषयक अनुमितिविषयिणी इच्छा इति शिशादेशायाः स्वरूपं दीजिति कृता उक्तमस्ति। तत्र सत्साध्यविशिष्टतत्पक्षविषयक अनुमितिविषयिणी इच्छा इत्येव उच्यते चेत् इयं विषयकत्वप्रकारिक अनुमितिविषयिणी इच्छा इत्येव उच्यते चेत् अनुमिति नाम अन्यानुमितिसामग्र्या असमविहित अनुमितिर्जायताम् इत्यादि इच्छानां संग्रहः न स्यात्। असत्यामपि सिद्धौ अन्यानुमितिसामग्र्या असमविहित अनुमितिर्जायताम् इत्यादि इच्छानां संग्रहः न स्यात्। एवं अनुनुगत इच्छापि काचिदस्ति। पर्वते वह्नेः अन्यज्ञानं जायताम् एतत्क्षणानन्तरक्षणे अनुमितिर्जायताम् इत्यादयः याः इच्छाः सन्ति तासाम् अनुगतरूपेण इच्छात्वं शिशाधीशात्वं न सम्भवति इति कृत्वा एवं विचारः तत्र प्रवृत्तः। तत्र अनुगत इच्छायाः अन्तिमं स्वरूपमेव उक्तमस्ति। तदन्यलिङ्गकत्व अप्रकारिका तदेव उक्तम्। अनुगत इच्छाः उक्ताः, तदनन्तरं प्रतिबन्धक इच्छा उक्ता, अनन्तरं उत्तेजक इच्छा उक्ता अस्ति। उत्तेजकीभूता इच्छा अन्ते वाच्या इत्यनेन उत्तेजकत्वं तत्र उत्तेजक इच्छा अन्ते प्रतिपादिता। तदन्यमात्रलिङ्गका अनुमिति इच्छा तदन्यमात्रलिङ्गकातिरिक्त अनुमिति इच्छा उत्तेजिका वाच्या इति उक्तमस्ति। तत्र अन्तिमं व्याख्यानमेवमस्ति। सल्लिङ्गकत्व तत्साध्यविशिष्टतत्पक्षविषयकत्वादिनिष्ठप्रकारता भिन्नप्रकारत्व अनिरूपित विशेषताशाली इच्छात्वेन अनुगमः उत्तेजकत्वं किञ्चिल्लिङ्गकत्वप्रकारकत्वम् अनावश्यकम् इत्यादिकम् उक्तमस्ति। तर्हि एतावत् स्थिते धूमेन वह्निमणिमिनियाम् आलोकेन वह्निमणिमिनियाम् इति इच्छानामपि तत्र उत्तेजकत्वं वक्तव्यं। पर्वतो वह्निव्यापि धूमवान् समूहवचनम् अस्ति, आदौ क्रमेण उच्यते। पर्वतो वह्निमान् वह्निव्यापि धूमवान् च इति समूहावरणपरामर्शः अस्ति। तदनन्तरक्षणे धूमेन वह्निमणिमिनियाम् इति इच्छा अस्ति चेत् तत्र अनुमितिरायाति। यदि तत्रैव आलोकलिङ्गकानुमितिर्भवति तत्र अनुमितिर्न भवति इति अनुभवबलात् पक्षता शरीरे शिशादेशा शरीरे तल्लिङ्गकत्वादीनां प्रवेशः अवश्यं कर्तव्येव भवति इति एतावता स्थितमस्ति। तर्हि तल्लिङ्गकत्व तत्साध्यविशिष्टतत्पक्षविषयकत्वनिष्ठप्रकारता भिन्नप्रकारत्व अनिरूपित विशेषताशाली इच्छात्वेन शिशादेशायाः निर्वचनं कर्तव्यमस्ति। तथा सति लिङ्गभेदेन पक्षता भिद्यते खलु इति चेत् तत्र उच्यते लिङ्गभेदेनापि लिङ्गविशेषेणापि नियन्त्रितं पक्षत्वं लिङ्गभेदेनापि पक्षत्वं भिन्नमेवेत्यर्थः इति गादाधि। विशेषशब्दस्य भेदः इत्यर्थः तत्र उक्तः। एवं नियन्त्रितं शब्दस्य भिन्नत्वम् इत्यर्थः तत्र उक्तः अस्ति इति कृत्वा लिङ्गभेदेन यथा साध्यादिभेदेन अपि शब्देन साध्यभेद समुच्चयः उच्यते। अतः यथा साध्यादिभेदेन पक्षतायाः भेदः इष्टः तथा लिङ्गभेदेन पक्षतायाः भेदः अवश्यं स्वीकर्तव्यः एव इति पङ्क्तेः व्याख्यानं जातम्। इदानीं तत्र शङ्का अस्ति। यदि एकविषयककार्यं प्रति कारणद्वयम् उच्यते तत्र व्यतिरेकव्यभिचारः भवति सामान्येन। पर्वतो वह्निमान् इत्याकारक अनुमितिस्तु एकैव, तादृश अनुमितेः कारणं द्वयमस्ति। आलोकलिङ्गक इच्छाविरहितसिद्धिभावः पक्षता इति एकं, धूमलिङ्गक इच्छाविरहितसिद्धिभावः पक्षता इति अपरं।
परन्तु कार्यम् एकमेव अस्ति इति कृत्वा यत्र धूमलिङ्गिकेच्छाविरविटसिद्धिभावो नास्ति आलोकलिङ्गकेच्छाविरविटसिद्धिभावादेव अनुमितिः जाता तत्र व्यतिरेकविचारः भवति खलु इति चेत् तर्हि कारितावच्छेदकसङ्कोचः कर्तव्यः यतोहि सामान्यतः अनुमितिं प्रति धूमलिङ्गिकेच्छाविरविटसिद्धिभावपक्षः इति वक्तुं न शक्यते अन्यथा घटानुमितिं प्रति तस्य कारणत्वं स्यात् तद्वारणाय तत्साध्यविषयकानुमितिं प्रति वन्य विषयकानुमिति वन्य शिशाधीशा विरह विशिष्ट अस्ति अग्रिमकोटि अस्ति सदैव अस्ति इति रीत्या वक्तव्यं भवति इति प्रश्ने इति समाधानम् उक्तं चेत् तर्हि प्रश्नः यत्र धूम आलोक उभयलिङ्गक परामर्शः धूमलिङ्गक इच्छा अर्थात वह्निव्यापी धूमवान् वह्निव्यापी आलोकवांश्च पर्वतो वह्निमान् इत्याकारक समूहालंबन ज्ञानं परामर्शात्मकं दोष संपादनाय अस्ति अकस्मात् आगतं संभवति चेत् उभयलिङ्गक नास्ति भिन्न भिन्न परामर्शः उभय समूहलंबन परामर्शः उभयलिङ्ग परामर्शः पूर्वं विचारितः वह्निव्यापी धूमवान् वह्निव्यापी आलोकवांश्च पर्वतो वह्निमान् इत्याकार समूहलंबन परामर्शः सिद्ध्यात्मक परामर्श उभयलिंग परामर्श भी अंगीकृतः तत्रापि अनुमितिरस्ति इति अंगीकृतं तत्र उभयवान् इति उभयविषये जायताम् इति इच्छायाः उत्तेजकत्वं न तु एकविषयक इच्छायाः उत्तेजकः इति विचारः तत्र समाप्तः अतः समूहालंबन इच्छा स्वीकृता उभयं नाम हेतु द्वयविषयक परामर्शः इति मया उक्तम् एकदा समूहालंबन इच्छा प्रत्येकं समूहालंबन इत्यर्थः तत्र तर्हि धूमेन तत्र परामर्शस्तु अस्ति उभयलिङ्गक उभयं उभयमपि तत्र लिङ्गमस्ति तत्र इत्यर्थः उभयमपि तत्र लिङ्गमस्ति उभयलिङ्गमपि तत्र अस्ति लिङ्गद्वयमपि तत्र विषयतया भासते इति अस्ति तत्र धूमलिङ्गकार्मिकी इच्छा एव अस्ति तदानीं तत्र जायमाना अनुमितिः यद्यपि धूमलिङ्गिका यथा धूमलिङ्गपरामर्शजन्या अस्ति तथा आलोकलिङ्गपरामर्शजन्यापि अस्ति आलोकलिङ्गपरामर्शाव्यवहितोऽत्र जायमानत्वात् आलोकलिङ्गपरामर्शजन्यतोऽपि तत्र अस्ति इति कृत्वा तत्र धूमलिङ्गकेच्छा एव अस्ति आलोकलिङ्गकेच्छा नास्ति इति कृत्वा आलोकलिङ्गकेच्छा विरह विशिष्ट सिद्धिरूप प्रतिबन्धकस्य तत्त्वसत्त्वात् सदभावरूप पक्षतायाः अभावात् कारणस्य तत्र तल्लिङ्गकत्व तल्लिङ्गिक तत्साध्य विशिष्ट तत्पक्ष विषयक अनुमितित्वरूप कारितावच्छेदक आक्रान्त अनुमितेः तत्र सत्त्वात् व्यतिरेक विचारः षडवस्थ एव खलु इति तत्र उक्तमस्ति तत्र समाधानम् उच्यते यत्र धूमलिङ्गकेच्छायाः उत्तेजकत्वं तत्रैव आलोकलिङ्गकेच्छायाः अपि तल्लिङ्गकपरामर्श विशिष्टत्वेन रूपेण उत्तेजकत्वं स्वीक्रियते अर्थात् प्रकृतस्थले धूमलिङ्गक इच्छा अस्ति आलोकलिङ्गिक इच्छा नास्ति अथापि आलोकलिङ्गिक इच्छायाः वस्तुतः धूम सिद्धिनिष्ठ प्रतिबन्धकतायाम् उत्तेजकत्वं वक्तव्यं तच्च प्रकृते वस्तुतः स्वरूपस्य नाम तादृश इच्छायाः अभावेपि तत्र यः परामर्शः अस्ति धूमलिङ्गक परामर्शः अथवा आलोकलिङ्गक परामर्शः आलोकलिङ्गक परामर्श विशिष्ट धूमलिङ्गकाणमिति इच्छा अपि तत्र उत्तेजिका भवितुमर्हति अतः प्रकृते तत्र व्यभिचारस्य अभावात् कोऽपि दोषो नास्ति इति चेत् तर्हि यत् भवता यथा किं स्वीकृतमस्ति अन्यलिङ्गक परामर्श स्थलेपि तदन्यलिङ्गक इच्छायाः उत्तेजकत्वम् अङ्गीकृतं चेत् तर्हि पूर्वं प्रतिबन्धकत्वम् एतादृशरीत्या भवता कल्पितं तदेव मास्तु प्रतिबन्धकत्वं मास्तु इति उच्यते चेत् तर्हि तादृश अन्यलिङ्गक परामर्श विशिष्ट सर्वसाधारण एकपक्षतायाः एव तत्र अक्षतत्वात् इति इदमस्ति
उचितत्वात् अतः सर्वत्र यत्किमपि भवतु धूमलिङ्गकपरामर्शकाणमिति वा भवतु आलोकलिङ्गकाणमिति परामर्शः भवतु सर्वत्र एकलिङ्गकाणमिति इच्छायाः एव उत्तरत्वं स्वीक्रियताम् अस्तु तदेव स्वीक्रियते चेत् लिङ्गविशेषेणापि इति ग्रन्थः असङ्गतिरस्ति अतः कथं दीनितगता एवम् उक्तमस्ति इति प्रश्ने समाधानमुक्तं तत्र कारितावच्छेदकं तु तद्लिङ्गकत्वविशिष्ट तत्साध्यविशिष्ट तत्पक्षविषयकाणमिति नास्ति किन्तु तल्लिङ्गकेच्छा विरह विशिष्ट सिद्धि विशिष्टान्य अनुमतित्वं तल्लिङ्गकेच्छा विरह विशिष्ट सिद्धि विशिष्टान्य अनुमतित्वमेव वक्तव्यं वैशिष्ट्यं च स्वसामानाधिकरण्य स्वाव्यवहितोत्तर क्षणोत्पत्तिगत्व यद् उभयसम्बन्धेन पङ्क्तौ तथा नास्ति अर्थस्तु अयमेव तत्र विशिष्टरूपेण उक्तमस्ति स्वसामानाधिकरण्यावच्छिन्न स्वाव्यवहितोत्तर क्षणोत्पत्तिगत सम्बन्धेन इति उक्तमस्ति अस्तु स अयम् उभयमेव अस्ति विशिष्टम् उक्तमस्ति उभयं इति स्वीकृतं मया उच्यते इति अस्ति तर्हि प्रकृते समन्वयः भवितुमर्हति प्रकृते स्थितिः कथमस्ति उभयलिङ्गकपरामर्शः समूहपरामर्शः अस्ति धूमलिङ्गके इच्छा अस्ति व्यतिरेकव्यभिचारस्तु कुत्र उक्तः आलोकलिङ्गके इच्छासिद्धभावस्य व्यतिरेकव्यभिचारः उक्तः अतः अत्र आलोकलिङ्गके इच्छा विरह विशिष्ट सिद्धिः गृह्यते तत् स्वसामानाधिकरण्यम् अनुमितेः अस्ति एवं स्व अव्यवहितोत्तर क्षणोत्पत्तिगत्वमपि अनुमितेः अस्ति इति कृत्वा तत्र अयमेव भेदः पूर्वपक्षतः अस्य कल्पस्य अयमेव भेदः यतोहि अनुमिति शरीरे किमपि न निविष्टम् अनुमितित्वम् इत्येव अस्ति तत् विशेषण शरीरे सर्वं निविष्टमस्ति इदानीं तदेव उच्यते अस्ति समापिते अव्यवहितोत्तरत्वम् अस्ति शरीरे अव्यवहितोत्तर तद्घटकमिति अव्यवहितत्वं तत् द्वितीयक्षणसाधारणं वा तृतीयक्षणमात्रवृत्तिकं वा उत तृतीयक्षणसाधारणं वा अव्यवहितत्वं ग्राह्यं यदि द्वितीयक्षणसाधारणं गृह्यते तर्हि अन्वयव्यभिचारः यदि तृतीयक्षणसाधारणं गृह्यते तर्हि व्यतिरेकव्यभिचारः भवति कथमिति चेत् अन्वयव्यभिचारः आदौ उच्यते सिद्ध्यात्मकपरामर्शः धूमलिङ्गके यत्किमपि इच्छा धूमलिङ्गके इच्छा अनुमितिः यत्र भवति तत्र धूमलिङ्गके इच्छा विरविष्ट सिद्धिः इति च प्रथमक्षणावच्छिन्ना या सिद्धिः सा तत्सामानाधिकरण अनुमितेः अस्ति एवं स्व अव्यवहितोत्तर क्षणोत्पत्तिगत्वमपि तत्र नास्ति यतोहि स्वम् इदमस्ति स्वम् इदं भवति स्वम् इयं सिद्धि द्वितीयक्षणसाधा अभिविधानं नाम स्वाधिकरण क्षणध्वंसाधिकरण क्षणध्वंस अनधिकरणत्वम् इति वक्तव्यं स्वं सिद्धि धूमलिङ्गके इच्छावृत्तिसिद्धि अस्ति स्वाधिकरण क्षणः प्रथमक्षणः यतोहि प्रथमक्षणे सिद्धिरेव अस्ति द्वितीयक्षणे इच्छा आगच्छति अतः प्रथमक्षणः धूमलिङ्गके इच्छाविरह विशिष्ट सिद्ध्यधिकरण क्षणः स्वाधिकरण क्षणः न शक्यते तत्र धूमलिङ्गके इच्छा अस्ति खलु धूमलिङ्ग विशेषणं नास्ति अतः धूमलिङ्गके इच्छाविरह विशिष्ट सिद्ध्यधिकरण क्षणः प्रथमक्षणः तद्ध्वंसाधिकरण क्षणः द्वितीयक्षणः तद्ध्वंसाधिकरणत्वमेव तृतीयक्षणे अनुमित्युत्पत्तिक्षणे अस्ति अनधिकरणत्वं नास्ति इति कृत्वा किं जातमिति चेत् स्वाव्यवहितोत्तर क्षणोत्पत्तिकत्वम् अनुमितेः नास्ति अतः एतासु उभयसम्बन्धेन सिद्धिविशिष्टान्या अनुमितिः सा शाता सिद्धिविशिष्टान्या अनुमितिः शाता इति कृत्वा तत्र कारणं न चिन्तव्या स्वाव्यवहितोत्तर क्षणोत्पत्तिकत्वं प्रथमक्षणे अस्ति समन्वयः खलु मया तदेव व्यतिरेकविचारः वक्तव्यः क्षन्तव्यः आदौ व्यतिरेकविचारः वक्तव्यः द्वितीयक्षणसाधारण अन्यथा उक्तं तृतीय धूमलिङ्ग आदौ धूमलिङ्गकपरामर्शः तथा तेन सह आलोकलिङ्गपरामर्शश्च समूहांश सिद्ध्यात्मकः अस्ति
अग्रिमक्षरे एका इच्छा धूमलिङ्गिका इच्छा इत्येव तत्र अस्ति धूमलिङ्गिकाणमिति इच्छा अस्ति अनन्तरम् अनुमितिः तदानीं तत्र व्यतिरेकविचारः भवति द्विक्षणमात्रवृत्ति अव्यवधाननिवेशपक्षे कथमिति चेत् स्वं धूमलिङ्गेच्छा विशिष्टसिद्धिः प्रथमक्षणे विद्यमाना सिद्धिः सिद्ध्यभावरूप कारणाभावे कार्योत्पत्तेः जायते तत्र स्वक्षणाधिकरणम् इत्युक्ते खलु तदुचित तावदेव शिशादिशा विरविशिष्टक्षणः प्रथमक्षणः ततः स्वाधिकरणक्षणः प्रथमक्षणः तद्वितीयक्षणः तद्ध्वंसाधिकरणक्षणः तदग्रिमक्षणः तद्ध्वंस अधिकरणक्षण एव अस्ति अनधिकरणं नास्ति इति कृत्वा अणुमित्युत्पत्तिक्षणस्य तादृश अव्यवहितत्वाक्रान्तत्वं नास्ति इति कृत्वा अव्यवहितत्वाक्रान्तत्वं नास्ति तदपि विशेषणमस्ति जायते इति कृत्वा तद्सिद्धिविशिष्टान्यानुमितिरेव अस्ति तत्र तृतीयक्षणसाध्यतिरेकविचारः कारणामपि कार्यपति व्यतिरेकविचारः भवति अतः तृतीयक्षणसाधारणं वक्तव्यं तच्च स्वध्वंसाधिकरणक्षणध्वंसा अनधिकरणत्वं तदानीम् अस्ति स्वध्वंसाधिकरणक्षणः तृतीयक्षणः तद्ध्वंसा अनधिकरणं तु स्वस्यैव क्षणस्य अस्ति इति कृत्वा विशिष्टत्वम् आगतं विशिष्टान्यत्वं नास्ति व्यतिरेकविचारो नास्ति तथा अस्ति अन्वयविचारो भवति यतोहि यत्र सिद्ध्यात्मपरामर्शात् इच्छा अनुमितिः भवति तत्र इच्छाविरविशिष्टक्षणं वक्तव्यं प्रथमक्षणः स्वध्वंसाधिकरणक्षणः तृतीयक्षण एव भवति सिद्धिविशिष्टत्वं सिद्धिविशिष्टान्यत्वं नागतमिति कृत्वा अन्वयविचारो भवति अतः एतत् कल्पे दोषः अस्ति खलु इति चेत् तदर्थं परिष्कारचतुष्टयम् उक्तमस्ति तत्र प्रथमः परिष्कारः अस्ति क्षणोत्पत्तिगतसम्बन्धेन अत्र स्वाधिकरणक्षणः इत्युच्यते चेत् द्वितीयक्षणमपि स्वीकर्तुं शक्यते इति कृत्वा तत्क्षणध्वंसोत्पत्तिक्षणः तृतीयक्षणः तत्क्षणोत्पत्तिगत्वम् अनुमितेः अस्ति इति कृत्वा विशिष्टत्वमेव अस्ति विशिष्टान्यस्ति व्यतिरेकविचारस्य अवकाशो नास्ति इति प्रथमकल्पः द्वितीयकल्पः स्वप्राक्कालावच्छिन्न शिशाधीशा खल्लिङ्गकेच्छाविरविशिष्टसिद्ध्यभावाधिकरणता विशिष्टसमवायः अनेन सम्बन्धेन सिद्धिविशिष्टान्यत्वं वक्तव्यं तथा सति स्वप्राक्कालावच्छिन्नाः अवच्छिन्ना या तल्लिङ्गकेच्छाविरविशिष्टसिद्ध्यभावाधिकरणता तत्र स्वप्राक्कालावच्छेदेन समवाय तद् समवायः इति द्वितीयकल्पः तृतीयकल्पस्तु नैव अवगतः स्ववृत्तिकृतिमत्व स्वप्रागभावत्व उभयसम्बन्धेन इति सामानाधिकरणम् इति अस्ति स्ववृत्तिकृतिमत्वम् इति कथमस्ति इति स्वपदेन सिद्धिग्राह्या तदपि योजितं परन्तु तत्रापि कश्चन क्लेशः अनुभूतः एकक्षणावच्छिन्नं कस्यापि नास्ति एकक्षणावच्छिन्नं कस्यापि नास्ति अतः सः क्लेशः स्थूलकालमादेव चतुर्थः कल्पः अस्ति स्वाधिकरणक्षणत्वावच्छिन्नध्वंस ध्वंसाधिकरणक्षणोत्पत्तिगत्वम् इत्येव इति रीत्या तत्र दोषवारणं कृतमस्ति इति कृत्वा अस्ति सुषितरूपेण समवायत्वं नास्ति प्रथमकल्पापेक्षया चतुर्थकल्पस्य को भेदः इति चेत् सामान्यधर्मावच्छिन्नप्रतियोगिता कर्तुम् अङ्गीकृत्य उक्तमिति कृत्वा चतुर्थकल्पस्य अवतरणिका अस्ति इति लिङ्गविशेषेणापि निन्दितं पक्षत्वम् इति ग्रन्थस्य लघुरूपेण व्याख्यानं कृतम् सम्माननं वा